जय माँ भारती। समाचार अखिल ब्रह्मांड की भूत भविष्य वर्तमान की अयं पीएमएस समाचार चैनल अस्ति। अत्र भवतां सर्वेषां हार्दिकं स्वागतम्। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिकाः वैष्णवी। अन्तर्राष्ट्रीय जगतः मालदीव धिक्कारिकेन हिंद महासागरे स्थित एकः देशः मिनिकोय आइलैंड अर्किपएलागो मध्ये 23 प्रवालद्वीपेषु एकः चीन भारतस्य लक्षद्वीपस्य उत्तर दक्षिण दिशायाम् अस्ति। अयं लक्षद्वीपसागरे स्थितः अस्ति। श्रीलङ्कायाः दक्षिण पश्चिम दिशातः 7 किलोमीटरे भारत मालद्वीप द्विपक्षीय सम्बन्धः अस्ति। देश दुनिया। केरल विमान घटनायां सर्वकार अनुसन्धानस्य आदेशः ददात्। अपराह् 2 कोषिकोडः आगच्छत् प्रथम दलः। शिक्षा। बिहार बोर्ड नामांकन 2.50% स्थानेभ्यः प्रथम सूची योजितम्। संस्कारः। अयोध्यायां सच्चतुर्गजे रचिस्ति मस्जिद बाबरी मस्जिद सदृश भविष्यति आकृति सुन्दरस्थाने उच्चकटिनक्यः चिकित्सालयः अपि। पर्यावरणः। हीरनदी पश्चिमे भारते गुजरातस्य एका नदी अस्ति यस्य स्रोतः पतितं वने सासा पर्वतानां पार्श्वे जलनिष्कासनं बेसिनस्य अधिकतमा लम्बाई 44 किलोमीटर बेसिनस्य कुल जल ग्रहण क्षेत्र 7.18 किलोमीटरस्य प्रमुख सहायिका नद्यः सरस्वती अम्फाकोई चौधारा सन्ति। अन्यज्ञात शाखा अयं नदीं तल्ला नगरं पार्श्वे पुनरचयत्। आविष्कारः। आनुवांशिकतायाः नियमः। मेण्डलस्य वशागत्य विधिम् आनुवांशिकतायाः विधिः अकथ्यते। अस्य सिद्धान्तानुसारः एकवंशतः द्वितीयवंशस्य लक्षणानां स्थानान्तरणं भवति। मेण्डलः अयं प्रयोगः मटरस्य पादपे अकरोत्। असौ सप्तयुगल लक्षणान् अण्वप्रयोगम् अकरोत्। नववंशः प्राप्तं करोत्। नववंशस्य अन्वेषणं करोत्। महापुरुषः। चैतन्य महाप्रभु। भवतः जन्म 18 फरवरी मासे 14/19 तमे अभवत्। अस्ति वैश्व सम्प्रदायस्य भक्तियुगस्य परम प्रचारकः भक्तिकालस्य प्रमुख कविषु एकः आसीत्। असौ वैष्णवानां गैर्य सम्प्रदायस्य आधारशिला स्थापितं करोत्। भजन गायकस्य एकः नवीन शैल्याः प्रादुर्भावः अकरोत्। राजनैतिक स्थिरतायाः दिवसेषु हिंदू मुस्लिम एकतायाः सद्भावनां प्रबलं करोत्। जातिभेद उच्च नीचस्य भावनां दूर कारयस्य शिक्षा ददात्। विलुप्त वृन्दावनमस्य च पूर्णवासितम् अकरोत्। स्वजीवनस्य च अन्तिके भागः तत्रैव व्यतीतं करोत्। तेन आरम्भकारितं महामन्त्रिणां संकीर्तनस्य अत्यन्त व्यापकः सकारात्मकः च प्रभावः इदानीं पश्चिम जगति पर्यन्तः अस्ति। राज्यः। तेलंगाना भारतस्य आन्ध्रप्रदेश राज्यतः भिन्नं भूत्वा अभवत्। भारतस्य 39 राज्ये अस्ति। हैदराबाद तटवर्षाय तेलंगानायाः आन्ध्रप्रदेशस्य च संयुक्तं रूपेण राजधानी अस्ति। अयं परतन्त्र भारतस्य हैदराबादख्य राजवाडायाः तेलुगु भाषा क्षेत्रेषु मिलित्वा अभवत्। तेलंगाना शब्दस्य अर्थः तेलुगु भाषिणः भूमेः 5 दिसम्बर 2000 मन्त्रिपरिषदस्य दलेन स्वीकृतं करोत्। फरवरी 2014 तेलंगानायाः अधिसूचितम् अभवत्। लोकसभायाः स्वीकृतं भवत्। राज्यसभायाः स्वीकृतं भवत् च। राष्ट्रपतेः हस्ताक्षरेण तेलंगाना औपचारिकेन भारतस्य 29तं राज्यतः अभवत्। यद्यपि लोकसभातः इमं विधेयकं पारितकाले आंशिकतः आक्रोशस्य कारणेन लोकसभा दूरदर्शनस्य प्रसारणम् अवरुद्धं कारितम् आसीत्। कृषिजगतः। शकरकन्दः। कोर्नवालु स्कूलस्य एकवर्षीय पादपः अस्ति। परम् अनुकूल परिस्थित्याम् अयं बहुवर्षीयः कर्तुं शक्यते। सपुष्पं पादपः अस्ति। अस्य रूपान्तरः एकमूलस्य उत्पत्तितनायाः प्रवसन्धे भवति यद् भूमेः अन्तिके प्रविष्टं क्रियते। अस्य पुष्पे मूले च कार्बोहाइड्रेट् प्राप्यते। अस्य मूलस्य वर्णः अल्पभूरा इति भवति। अयं स्वान्तिके भोजन संग्रहः करोति। फलं। गन्ना। देशस्य प्रमुख
नगदी फसलः अस्ति येन शर्करा गुडमदादयः निर्माणानि भवन्ति। अस्य उत्पादनः सर्वेषु ब्राजील् देशे भवति। भारते च अस्य उत्पादकता अखिल विश्वस्य द्वितीयस्थानम् अस्ति। अस्य कृषि बृहत् संख्यासु जनाः रोजगारं ददन्ति। देशमुद्रा च प्राप्तुम् एका महत्वपूर्णा भूमिकायाः निर्वाहः करोति। पुष्पं गुलखैरा तुक्निखत्ते एकः मौसमी पादपस्य बीजम् अस्ति यतः कीमी औषध्यां प्रयोगः क्रियते। अस्य पादपान् वाटिकायां सुन्दरताया कृते आरोप्यते। इदं हौलिकालस्य नामतः मुख्यरूपेण जनाः कथ्यते। गुलखैरा नामतः प्रसिद्धः अस्ति। इदं मैलो परिवारस्य पादपः अस्ति। हकीमस्य एकः बैरिटिकस्य खातमी अस्ति। अस्य बीजं खत्मे मूलं च रेशा खत्मी नामतः प्रयोगः करोति। अस्य पुष्पं विभिन्नवर्णानां भवन्ति। ब्रह्माण्डः ग्रीन्लैण्ड् विश्वस्य एकः विशालसिक्ता स्थानम् अस्ति। गणित स्कॉटलैण्ड् निवासी जॉन एपियरेन प्रतिपादितः लघुगणकः एकः ईदृशगणितीय युक्तिः अस्ति यस्य प्रयोगेन गणितीयगणनान् लघु कर्तुं शक्यते। अस्य प्रयोगेन गुणा भाज्यसदृश बिलिस् प्रक्रियायां योग-त्रीन् क्रियाप्रवृत्ति अपेक्षाकृत सरल प्रक्रियासु परिवर्तितं क्रियते। सगन कपीड परिकल्पनयोः च आगतः पूर्वे विलिस् गणितीय गणना लघुगणकस्य सहयोगेन एव क्रियते। आयुर्वेदः सोमबली पुरातनदन्त वेदेषु सोमवल्यः महत्त्वोपयोगितायाः च व्यापकः उल्लेखः मिलति। अनादिकालतः देवी देवता ऋषि मुनीन् च चिरायुकार्तं बलप्रदान कारतवनः पादपः अस्ति। सोमबली कथितम् अस्ति यत् रिवा जनपथस्य सघनवनेषु अस्य पादपः इदानीमपि प्राप्यते। अस्य वनस्पतिक नाम सारकोस्टिमा एकेडियम सूच्यते। अस्य कतिपयप्रकाराणां प्रजातयः प्राप्यन्ते। अद्यस्य प्रमुखघटनाक्रमः 1762 अगस्त क्रान्ति भारत छोड़ो आन्दोलनस्य प्रारम्भः। तिब्बतस्य गन्तु प्रान्ते भ्रंशवृष्टि उपरान्त् अभवत्। भूस्खलनतः 100 जनानां मृत्युः अभवन्। अनुमानतः 200 जनाः लोपिताः अभवन्। 1755 भीष्म सहारणीय आधुनिक हिंदी साहित्यस्य प्रमुख स्थानेषु एकस्य जन्म अभवत्। दक्षिण अफ्रीकायाः अभिनेत्री चार्लिस् थरनस्य जन्मः। मौसमः देशस्य विभिन्न भागेषु जलप्रलयस्य स्थितिः। तापक्रमः पटना 63 डिग्री सेल्सियस, दिल्ली 63 डिग्री सेल्सियस। विविधा श्रीराम जन्मभूमि आंदोलनः। भारत जगत् संभवतः एकः दृश्य देशः अस्ति यत्र अहन्यां कारतम् एकः दृश्यचित्रे उपस्थितम् अस्ति। यम् अभियानपक्षेण न्यायालये उपस्थितं कारितम्। 5 दशक पूर्वे कारितम् एकः अतिक्रमणस्य विवादः मन्यते यस्य न प्रत्यक्षदर्शी अस्ति न कोऽपि लिखितः करगत प्रमाणं मिलति। 7 दिसम्बर 1992 तमे केन्द्रशासितायां विराजितः भारतीय जनता पार्टी संस्थानस्य शीर्ष नेता ऐतिहासिकम् भवन् यत् भारतीय जनानां कृते पुरातात्विक सत्यस्य एकः भागः आसीत् यद्वतस्तः कर्तुं सुनियोजितः काण्डस्य विषये अयोध्यायां सम्मिलिताः अभवन्। इमे नेत्र उपप्रधानमन्त्री भूतवान् श्रीलाल कृष्ण आडवाणी यः दलस्य प्रभावशाली विधिकातः अभ्यहरीत्। उमा भारती या वर्तमाने श्री नरेन्द्र मोदी सर्वकारे केन्द्रीय मंत्री अस्ति। कतिपय लघु बृहत् सकत्यः योजितवन्तः आसन्। षोडशशताब्द्याः बाबरी मस्जिद विंशस्य पूर्वपीठिकायां भाजपा विश्वत्रुप्रचार अभियान चालितं यस्य लक्ष्यमासीत् हिन्दुमतदानस्य प्राप्तं कारितम् आसीत्। अस्मिन् यत् राम जन्मभूमि आन्दोलनस्य आरम्भस्य अर्थम् आसीत् तत्रैकस्य राम मन्दिरस्य निर्माणम् आसीत्। अयम् आन्दोलनस्य आधारस्य त्रयः प्रतिबद्धता आसन्। अस्य प्रतिबद्धतायाः कृते तथाकथितरूपे हिन्दी आस्थातः चालितम् अस्मिन् कार्ये कस्य कार्ये कोऽपि स्थानम् आसीत्। न्यायसंवादिनकास्ततः चालितं कोऽपि लोकतन्त्रे अस्मिन् प्रतिबद्धता अयम् आसीत् यतः यः देवतां हिन्दु सर्वत्र विद्यमान ईश्वरस्य दृश्यं मन्यते ते वस्तुतः एकः ऐतिहासिकः व्यक्तिः आसीत्।
द्वितीयस्य जन्म तत् स्थाने अभवत्। तत् स्थाने बाबरी मस्जिद् विद्यमाना आसीत्। तृतीय च इमं मस्जिदं यदि आवश्यकता भवेत् तु बलपूर्वक अपसारितं कारितम् आसीत्। यतोहि तत् स्थाने भव्यदेवालयः भवितुं शक्यते। तद् भव्य यद् बाबरेण कथित रूपेण विध्वंस कारितं पूर्वे आसीत् इति वार्ता वैष्णव विदधातु। स्वस्थं वस, प्रसन्नं वस। माँ भारती की जय। ॐ द्यौः शान्तिरन्तरिक्ष ॐ शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्ति ब्रह्म शान्तिः सर्वगुण शान्ति शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ शान्तिः शान्तिः शान्तिः।